सहस्रशीर्षा पुरुषः सहस्राष्टसहस्रपात् स भूमिं विश्वतोर्त्वा अत्यतिष्ठत्साङ्गलं पुरुष एवेदगुं सर्वं यद्भोसं यस्य भ्रयुं उतामृतत्वशेषानः అవునయ్య తేని శేష తీసుకోండి उतामृतत्वशेषानः यधन्नीनातिरोहते यतावानस्य महिमान् पुरुषः पादोऽस्य भवात् पुनः ततो विश्वन्यक्रामतो शासनामसने अभि तस्मात् विराजजायत वीराजते पुरुषः स जातोऽत्यर्चितः पश्चात् भूमधो पुरः यत्पुरुषेण हविषाते पुरुषः स जातोऽत्यर्चितः पश्चात् भूमधो पुरः यत्पुरुषेण हविषा देवायज्ञमतन्वतः वसन्तो अस्यासीदाज्ञं ग्रीष्मैर्मसनद्रविः तथास्या सम्पादेदयः त्रिसप्तसन्निधत्कृताः देवाय दिक्कुन्तमानाः आता पुरुषं पशुं त्वमैजुम्बरिषि